श्रीहरये नमः। द्वादशस्कन्धः अथ प्रथमोऽध्यायः। राजोवाच स्वधाम अनुगते कृष्णे यदुवंशविभूषणे कस्य वंशः अभवत् पृथ्व्याम् एतद् आचक्ष्व मे मुने। श्रीशुकौवाच यो अन्त्यः पुरञ्जयः नाम भाव्यः बार्हद्रथः नृप तस्य अमात्यः तु शुनकः हत्वा स्वामिनमात्मजं प्रद्योतसज्ञं राजानं कर्ता यत् पालकः सुतः विशाखयूपः तत्पुत्रः भविता राजकः ततः नन्दिवर्धनः तत्पुत्रः पञ्चप्रद्योतनाः इमे अष्टत्रिंशोत्तरशतं वोक्ष्यन्ति पृथिवीं नृपाः। शिशुनागः ततो भाव्यः काकवर्णः तु तत्सुतः क्षेमधर्मा तस्य सुतः क्षेत्रज्ञः क्षेमधर्मजः विधिसारः सुतः तस्य अजातशत्रुः भविष्यति दर्भकः तत्सुतः भावी दर्भकस्य अजयः स्मृतः नन्दिवर्धन आजेयः महानन्दिः सुतस्ततः शिशुनागाः 10 एव एते 60 उत्तरशतत्रयं समाभोक्ष्यन्ति पृथिवी कुरुश्रेष्ठ खलौ नृपाः। महानन्दिसुतः राजन् शूद्री गर्भ उद्भवः बली महापद्मपतिः कश्चित् नन्दः क्षत्र विनाशकृत् ततो नृपाः भविष्यन्ति शूद्रप्रायाः तु अधार्मिकाः। स एकछत्रां पृथिवीम् अनुल्लङ्घित शासनः शासिष्यति महापद्मः द्वितीय इव भार्गवः तस्य च 8 भविष्यन्ति सुमाल्यप्रमुखाः सुताः य इमां भोक्ष्यन्ति महीं राजानः स्म 100 समाः। नवनन्दान् द्विजः कश्चित् प्रपन्नान् उद्धरिष्यति तेषाम् अभावे जगतीं मौर्याः भोक्ष्यन्ति वै कलौ स एव चन्द्रगुप्तं वै द्विजः राज्ये अभिषेच्यति तत्सुतः वारिसारः तु ततश्च अशोकवर्धनः सुयशाभाविता तस्य सङ्गतः सुयशः सुतः शालिशूकः ततस्तस्य सोमशर्मा भविष्यति शतधन्वा ततस्तस्य भविता तद्बृहद्रथः मौर्याः हि एते 10 नृपाः 37 समाभोक्ष्यन्ति पृथिवीं खलौ कुरुकुल उद्वः हत्वा बृहद्रथं मौर्यं तस्य सेनापतिः कलौ पुष्यमित्रः तु शुङ्गाह्वः स्वयं राज्यं करिष्यति अग्निमित्रः ततस्तस्मात् सुज्येष्ठः अथ भविष्यति वसुमित्रः भद्रकश्च पुलिन्दः भविता ततः ततो घोषः सुतः तस्मात् वज्रमित्रः भविष्यति ततो भागवतः तस्मात् देवभूतिः इति श्रुतः शुङ्गादश एते भोक्ष्यन्ति भूमिं वर्षशताधिकं ततः कण्वान् इयं भूमिः यास्यति अल्पगुणान् नृप शुङ्ग हत्वा देवभूतिं कण्वः अमात्यः तु कामिनं स्वयं करिष्यते राज्यं वसुदेवः महामतिः तस्य पुत्रस्तु भूमित्रः तस्य नारायणः सुतः नारायणस्य भविता सुशर्मा नाम विश्रुतः कण्व अयनाः इमे भूमिं 44 शतानि 3 भोक्ष्यन्ति वर्षाणां च कलौ युगे हत्वा कण्वं सुशर्माणं तद्भृत्यः वृषलः बली गां भोक्ष्यति आन्ध्रजातीयः कञ्चित् कालम् असत्तमः कृष्णनाम अथ तद्भ्राता भविता पृथ्वीपतिः श्रीशान्तकर्णः तत्पुत्रः पौर्णमासः तु तत्सुतः लम्बोदरः तु तत्पुत्रः तस्मात् चिबिलकः नृपः मेघस्वातिः चिबिलकात् अठमानः तु तस्य च अनिष्टकर्म हालेयः तलकः तस्य च आत्मजः पुरीशबीरुः तत्पुत्रः ततः राजा सुनन्दनः चकोरः बहवः यत्र शिवस्वातिः अरिन्दमः तस्यापि गोमतीपुत्रः पुरीमान् भविता ततः
मेधशिरा शिवस्कन्दः यज्ञश्रीः तत्सुतः ततः विजयः तत्सुतः भाव्यः चन्द्रविज्ञः स लोमदिः एते 30 नृपतयः 4 अब्धशतानि च 55 च पृथिवीं बोक्ष्यन्ति कुरुनन्दन 7 आबीराः आवभृत्याः 10 गर्दभिनः नृपाः कङ्काः 16 भूपालाः भविष्यन्ति अतिलोलुपाः ततः 8 यवनाः भाव्याः 14 तुरुष्ककाः भूयः 10 गुरुण्डाश्च मौनाः 11 एव तु एते बोक्ष्यन्ति पृथिवीं 10 वर्षशतानि च 9 अधिकां च 90 मौनाः 11 क्षितिं बोक्ष्यन्ति अब्धशतानि अङ्गत्रीणि तैः संस्थिते ततः किलिकिलायां नृपतयः भूतनन्दः अथ वङ्गिरिः शिशुनन्दिः च तद्भ्राता यशोनन्दिः प्रवीरकः इत्येते वै वर्षशतं भविष्यन्ति अधिकानि 6 तेषां 13 सुताः भवितारश्च बाह्लिकाः पुष्पमित्रः अथ राजन्यः दुमित्रः अस्य तथैव च एककाला इमे भूपाः 7 आन्ध्राः 7 कोसलाः विदूरपतयः भाव्याः निषदाः तत एव हि मागधानां तु भविता विश्वस्फूर्जिः पुरञ्जयः करिष्यति अपरः वर्णान् पुलिन्द यदु मद्रकान् प्रजाश्च अब्रह्मभूयिष्ठाः स्थापयिष्यति दुर्मतिः वीर्यवान् छत्रम् उत्साद्य पद्मवत्यां स वैपुरी अनुगङ्गाम् आप्रयागं गुप्तां बोक्ष्यति मेदिनीं सौराष्ट्र अवन्ति आबीराश्च शूराः अर्बुदमालवाः व्रात्यादुजाः भविष्यन्ति शूद्रप्रायाः जनाधिपाः सिन्धोः तटं चन्द्रभागां कौन्तीं काश्मीरमण्डलं बोक्ष्यन्ति शूद्रा वरात्याद्याः म्लेच्छाश्च अब्रह्मवर्चसः तुल्यकालाः इमे राजन् म्लेच्छप्रायाश्च भूभृतः एते अधर्म अनृतपराः फल्गुदाः तीव्रमन्यवः स्त्रीबाल गोद्विजग्नाश्च परदार धन आदृताः उदित अस्तमितप्रायाः अल्पसत्व अल्पक आयुषः असंस्कृताः क्रियाहीनाः रजसा तमसा आवृताः प्रजाः ते बच्चयिष्यन्ति म्लेच्छाः राजन्यरूपिणः तन्नाताः ते जनपदाः तत्शील आचारवादिनः अन्योन्यतः राजभिश्च क्षयं यास्यन्ति पीडिताः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे प्रथमोऽध्यायः श्रीहरये नमः। अथ द्वितीयोऽध्यायः श्रीशुक उवाच ततश्च अनुदिनं धर्मः सत्यं शौचं क्षमादया कालेन बलिना राजन् नक्ष्यति आयुः बलं स्मृतिः वित्तमेव कलौ नॄणां जन्म आचारगुणोदयः धर्मन्यायव्यवस्थायां कारणं बलमेव हि दाम्पत्ये अभिरुचिः हेतुः माया एव व्यावहारिके स्त्रीत्वे पुंस्त्वे च हि रतिः विप्रत्वे सूत्रमेव हि लिङ्गमेव आश्रम आख्यातौ अन्योन्य आपत्तिकारणम् आवृत्या न्याय दौर्बल्यं पाण्डित्ये चापलं वचः अनाढ्यता एव असाधुत्वे साधुत्वे दम्भ एव तु स्वीकार एव च उद्वाहे स्नानं एव प्रसादनं
दूरे वारि अयनं तीर्थं लावण्यं केशधारणम् उदरं भरता स्वार्थः सत्यत्वे द्राष्ट्यमेव हि दक्षं कुटुम्बभरणं यशो अर्थे धर्मसेवनम् एवं प्रजाभिः दुष्टाभिः आकीर्णे श्रुतिमण्डल ब्रह्मवित् क्षत्रशूद्राणां यो बलि भविता नृपः प्रजाः लुब्धैराजन्यैः निर्घृणैः दस्युधर्मभिः आच्छिन्नदारद्रविणाः यास्यन्ति गिरिकाननं शाखामूल आमिषक्षौद्र फलपुष्प अष्टिभोजनाः अनावृष्ट्या विनक्ष्यन्ति दुर्भिक्षकरपीडिताः शीतवात आतप प्रावृट् हिमैः अन्योन्यतः प्रजाः क्षुत्पृड्भ्यां व्याधिभिश्चैव सन्तप्स्यन्ते च चिन्तया 30-20 वर्षाणि परम आयुः कलौ नृणां क्षीयमाणेषु देहेषु देहिनां कलिदोषतः वर्णाश्रमवतां धर्मे नष्टे वेदपते नृणां पाखण्डप्रचुरे धर्मे दस्युप्रायेषु राजसो चौर्य अनृतवृताहिंसा नानावृत्तिषु वैदृशो शूद्रप्रायेषु वर्णेषु चागप्रायासु धेनुषु गृहप्रायेषु आश्रमेषु यौनप्रायेषु बन्धुषु अणुप्रायासु ओषधीषु शमीप्रायेषु स्थास्नुषु विद्युत्प्रायेषु मेघेषु शून्यप्रायेषु सद्मसु इत्थं कलौ गतप्राये जने तु करधर्मिणी धर्मत्राणाय सत्त्वेन भगवान् अवतरिष्यति चराचरगुरोः विष्णोः ईश्वरस्य अखिलात्मनः धर्मत्राणाय साधूनां जन्म कर्म अपनुत्तये ग्राममुख्यस्य ब्राह्मणस्य महात्मनः भवने विष्णुयशसः कल्किः प्रादुर्भविष्यति अश्वम् आशुगम् आरुह्य देवदत्तं जगत्पतिः असिना असाधुदमनम् अष्टैश्वर्यगुणान्वितः विचरन् आशुना क्षोण्यां हयेन अप्रतिमद्युतिः नृपलिङ्गच्छदः दस्योन् कोटिशः निहनिष्यति अथ तेषां भविष्यन्ति मनांसि विशदानि वै वासुदेव अङ्गराग अतिपुण्यगन्ध अनिलस्पृशां पौरजानपदानां वै हतेषु अखिलदस्युषु तेषां प्रसाविसर्गश्च स्थविष्टः सम्भविष्यति वासुदेवे भगवति सत्त्वमूर्तौ हृदि स्थिते यदा अवतीर्णः भगवान् कल्किः धर्मपतिः हरिः कृतं भविष्यति तदा प्रजासूतिश्च सात्विकी यदा चन्द्रश्च सूर्यश्च तथा तिष्य बृहस्पति एकराशौ समेष्यन्ति तदा भवति तत्कृतं ये अतीता वर्तमाना ये भविष्यन्ति च पार्थिवाः ते उद्देशतः प्रोक्ताः वंशीयाः सोमसूर्ययोः आरभ्य भवतः जन्म यावन्नन्द अभिषेचनम् एतद्वर्षसहस्रं तु 115 सप्तर्षीणां तु यौ पूर्वौ दृश्येते उदितौ दिवि तयोस्तु मध्ये नक्षत्रं दृश्यते यत् समं निशि तेन एते ऋषयः युक्ताः तिष्ठन्ति अब्धशतं नृणाम् ये त्वदीये द्विजाः काले अधुना च आश्रिता मगाः विष्णोः भगवतः भानुः कृष्ण आख्यः असौ दिवं गतः तदा अविशत् कलिः लोकं पापे यद्रमते जनः यावत् स पादपद्माभ्यां स्पृशन् आस्ते रमापतिः तावत् कलिः वै पृथिवीं पराक्रान्तुं न च अशकत् यदा देवर्षयः 7 मगासु विचरन्ति तदा प्रवृत्तस्तु कलिः 12 अब्धशतात्मकः
यदा मगाभ्यः यास्यन्ति पूर्वाषाढां महर्षयः तदा नन्दात् प्रभृति एष कलिः वृद्धिं गमिष्यति। यस्मिन् कृष्णः दिवं यातः तस्मिन् एव तदा अहनि प्रतिपन्नं कलियुगमिति प्राहुः पुराविदः। दिव्य अब्दानां सहस्रान्ते चतुर्थे तु पुनः कृतं भविष्यति यथा नृणां मनः आत्मप्रकाशकम् इति एष मानवः वंशः यथा संख्यायते भुवि तथा विक्षूद्रविप्राणां तास्ताः ज्ञेयाः युगे युगे। एतेषां नाम लिङ्गानां पुरुषाणां महात्मनां कथामात्र अवशिष्टानां कीर्तिरेव स्थिता भुवि। देवापि शन्तनोः भ्राता मरुहुच इक्ष्वाकु वंशजः कलापग्राम आसाते महायोगबल अन्वितौ तौ इह एत्य कलेः अन्ते वासुदेव अनुशिक्षितौ वर्णाश्रमयुतं धर्मं पूर्ववत् प्रतयिष्यतः। कृतं ते त्रेधा द्वापरं च कलिश्च इति चतुर्युगम् अनेन क्रमयोगेन भुवि प्राणिषु वर्तते। राजन् एते मया प्रोक्ता नरदेवाः तथा अपरे भूमौ ममत्वं कृत्वा अन्ते हित्वा इमां निधनं गताः। कृमि विट् भस्म संज्ञान्ते राजनाम्नः अपि यस्य च भूतदृक् तत्कृते स्वार्थं किं वेद निरयः यतः। कथं सा इयम् अखण्डा भूः पूर्वैः मे पुरुषैः धृता मत्पुत्रस्य च पौत्रस्य मत्पूर्वा वंशजस्य वा तेजः अप् अन्नमयं कायं गृहीत्वा आत्मतया अबुधाः महीं ममतया च उभौ हित्वा अन्ते अदर्शनं गताः। ये भूपतयः राजन् भुञ्जन्ति भुवम् ओजसा कालेन ते कृताः सर्वे कथामात्राः कथासु च। इति श्रीमद्भागवते महापुराणे पारमहंस संहितायां 12 स्कन्धे द्वितीयोऽध्यायः। श्रीहरये नमः। अथ तृतीयोऽध्यायः। श्रीशुक उवाच दृष्ट्वा आत्मनि जये व्यग्रान् नृपान् हसति भूरियम् अहो मां विजिगीषन्ति मृत्योः क्रीडनकान् नृपाः कामयेष नरेन्द्राणां मोगः स्यात् विदुषामपि येन फेनोपमे पिण्डे ये अतिविश्रम्बिता नृपाः पूर्वं निर्जित्य षड्वर्गं जेष्यामः राजमन्त्रिणः ततः सशिव पौर आप्त करीन्द्रान् अस्य कण्टकान् एवं क्रमेण जेष्यामः पृथिवीं सागरमेखलाम् इति आशाबद्धहृदयाः न पश्यन्ति अन्तिके अन्तकम् समुद्र आवरणं जित्वा मां विशन्ति अब्धिम् ओजसा कियत् आत्मजयः जयस्य एतत् मुक्तिः आत्मजये फलं यां विसृज्य एव मनवः तत्सुताश्च कुरुद्वः गता यथा आगतं युद्धे तां मां जेष्यन्ति अबुद्धयः मत्कृते पितुपुत्राणां भ्रातॄणां चापि विग्रहः जायते हि असतां राज्ये ममता बद्धचेतसां मम एव इयं मही कृष्ण न ते मूढ इति वादिनः स्पर्धमाना मितः घ्नन्ति म्रियन्ते मत्कृते नृपाः पृथुः प्रूरवा गादिः नहुषः भरतः अर्जुनः मान्धाता सगरः रामः खट्वाङ्गः दुन्दुहा रघुः तृणबिन्दुः ययातिश्च शर्यातिः शन्तनुः गयः भगीरथः कुवलयाश्वः ककुस्तः नैषधः नृगः हिरण्यकशिपुः वृत्रः रावणः लोकरावणः नमुचिः शम्बरः भौमः हिरण्याक्षः अथ तारकः अन्ये च बहवः दैत्याः राजानः ये महेश्वराः सर्वे सर्वविधः शूराः सर्वे सर्वजितः अजिताः ममतामयि अवर्तन्तः कृत्वा उच्चैः मर्त्यधर्मिणः कथा अवशेषाः कालेन हि अकृतार्थाः कृताः विभो
कथा इमाः ते कथिता महीयसां विधाय लोकेषु यशः परेयुषां विज्ञानवैराग्यविवक्षया विभो वचो विभूतिः न तु पारमार्थ्यं यः तु उत्तमश्लोकगुणानुवादः सङ्गीयते अभीक्ष्णम् अमङ्गलग्नः तमेव नित्यं शृणुयाद् अभीक्ष्णं कृष्णे अमलां भक्तिम् अभीप्समानः राजोवाच केन उपायेन भगवन् कलेः दोषान् कलौ जनाः विदमिष्यन्ति उपचितान् तन्मे ब्रूहि यथा मुने युगानुयुगधर्मांश मानं प्रलयकल्पयोः कालस्य ईश्वररूपस्य गतिं विष्णोः महात्मनः श्रीशुक उवाच कृते प्रवर्तते धर्मः चतुष्पात् तज्जनैः धृतः सत्यं दया तपः दानम् इति पादा विभोः नृप सन्तुष्टाः करुणाः मैत्राः शान्ताः दान्ताः तितिक्षवः आत्मा रामाः समदृशः प्रायशः श्रमणाः जनाः त्रेतायां धर्मपादानां तुर्य अंशः हीयते शनैः अधर्मपादैः अनृतहिंसा असन्तोषविग्रहैः तदा क्रिया तपोनिष्ठाः न अतिहिंस्राः न लम्पटाः त्रैवर्गिकाः त्रयीवृद्धाः वर्णाः ब्रह्मोत्तरा नृप तपसत्यदयाधानेषु अर्धं ह्रसति द्वापरे हिंसा अतुष्टि द्वेषैः धर्मस्य अधर्मलक्षणैः यशस्विनः महाशालाः स्वाध्याय अध्ययने रताः आढ्याः कुटुम्बिनः हृष्टाः वर्णाः क्षत्रद्विजोत्तराः खलौ तु धर्महेतूनां तुर्यशः अधर्महेतुभिः येदमानैः क्षीयमाणः हि अन्ते सोऽपि विनक्ष्यति तस्मिन् लुब्धाः दुराचाराः निर्दयाः शुष्कवैरिणः दुर्भगाः भूरितशाश्च शूद्रदशोत्तराः प्रजाः सत्त्वं रजस्तम इति दृश्यन्ते पुरुषे गुणाः कालसञ्जोतिताः ते वै परिवर्तन्ते आत्मनि प्रभवन्ति यदा सत्त्वे मनो बुद्धि इन्द्रियाणि च तदा कृतयुगं विद्यात् ज्ञाने तपसि यदृचिः यदा धर्म अर्थकामेषु भक्तिः भवति देहिनां तदा त्रेतारजो वृत्तिः इति जानीहि बुद्धिमान् यदा लोभस्तु असन्तोषः मानः दम्भो अथ मत्सरः कर्मणां चापि काम्यानां द्वापरं तद्रजस्तमः यदा माया अनृतं तन्द्रा निद्रा हिंसा विष अदनं शोको मोहो भयं दैन्यं स कलिः तामसः स्मृतः यस्मात् क्षुद्रदृशः मर्त्याः क्षुद्रभाग्याः महाशनाः कामिनः वित्तहीनाश्च स्वैरिण्यश्च स्त्रियः असतीः दस्यु उत्कृष्टा जनपदाः वेदाः पाखण्डदूषिताः राजानश्च प्रजाभक्षाः शिशिन उदरपराद्विजाः अव्रतावटवः अशौचा भिक्षवश्च कुटुम्बिनः तपस्विनः ग्रामवासाः न्यासिनः अत्यर्थलोलुपाः ह्रस्वकायाः महा आहाराः भूरि अपत्याः गतह्रियः शश्वत्कटुकभाषिण्यः चौर्यमाया उरुसाहसाः पणयिष्यन्ति वै क्षुद्राः किराटाः कूटकारिणः अनापदि अपि मन्स्यन्ते वार्तां साधु जुगुप्सितां पतिं त्यक्षन्ति निर्द्रव्यं भृत्याः अपि अखिल उत्तमं भृत्यं विपन्नं पतयः कौलं गाश्च अपयस्विनीः पितृभ्रातृसुहृज्ञातीन् हित्वा सौरतसौहृदाः ननान्द्रुश्यालसंवादाः दीनाः स्त्रैणाः कलौ नराः शूद्राः प्रतिगृहीष्यन्ति तपो वेश उपजीविनः धर्मं वक्ष्यन्ति अधर्मज्ञाः अधिरुह्य उत्तम आसनं नित्यम् उद्विग्नमनसः दुर्भिक्षकरकर्षिताः निरन्ने भूतले राजन् अनावृष्टिभयातुराः वासः अन्नपान शयन व्यवाय स्नानभूषणैः
हीनाः पिशाच सन्दर्शाः भविष्यन्ति कलौ प्रजाः कलौ काकिनिके अपि अर्थे विगृह्य त्यक्तसौहृदाः त्यक्षन्ति च प्रियान् प्राणान् हनिष्यन्ति स्वकानपि न रक्षिष्यन्ति मनुजाः स्थविरौ पितरौ अपि पुत्रान् सर्वार्थकुशलान् क्षुद्राः शिशन उदम्बराः कलौ न राजन् जगतां परं गुरुं त्रिलोकनाथ आनतपादपङ्कजं प्रायेण मर्त्याः भगवन्तमच्युतं यक्ष्यन्ति पाखण्डविभिन्नचेतसः यन्नामधेयं म्रियमाणः आतुरः पतन् स्खलन् वा विवशः गृणन् पुमान् विमुक्तकर्म अर्गल उत्तमां गतिं प्राप्नोति यच्छन्ति न ते कलौ जनाः पुंसां कलिकृतान् दोषान् द्रव्यदेश आत्मसम्भवान् सर्वान् हरसि चित्तस्थः भगवान् पुरुषोत्तमः श्रुतः संकीर्तितः ध्यातः पूजितश्च आदृतः अपि वा नृणां दुनोति भगवान् हृत्तः जन्म अयुत अशुभम् यथा हेम्नि स्थितः वह्निः दुर्वर्णं हन्ति धातुजम् एवम् आत्मगतः विष्णुः योगिनाम् अशुभ आशयं विद्यातपप्राणनिरोधमैत्री तीर्थ अभिषेक व्रतदानजप्यैः न अत्यन्तशुद्धिं लभते आत्मरामाः यथा हृदिस्ते भगवती अनन्ते तस्मात् सर्वात्मना राजन् हृदिस्थं कुरु केशवं म्रियमाणः हि अवहितः ततो यासि परां गतिं म्रियमाणैः अभिध्येयः म्रियमाणैः अभिध्येयः भगवान् परमेश्वरः आत्मभावं नयति अङ्ग सर्वात्मा सर्वसंश्रयः कलेः दोषनिधे राजन् अस्ति हि एकः महान् गुणः कीर्तनोदेव कृष्णस्य मुक्तसङ्गः परं व्रजेत् कृते यद्ध्यायतः विष्णुं त्रेतायां यजतः मकैः द्वापरे परिचर्यायां कलौ तद् हरिकीर्तनात् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे तृतीयोऽध्यायः। श्रीहरये नमः। अथ चतुर्थोऽध्यायः। श्रीशुक उवाच कालः ते परमाणु आदि द्विपरार्ध अवधिः नृप कथितः युगमानं च शृणु कल्पलयौ अपि चतुर्युगसहस्रं च ब्रह्मणः दिनमुच्यते स कल्पः यत्र मनवः चतुर्दशः विशाम्पते तदन्ते प्रलयः तावान् ब्राह्मी रात्रिः उदाहृता त्रयो लोकाः इमे तत्र कल्पन्ते प्रलयाय हि एष नैमित्तिकप्रोक्तः प्रलयः यत्र विश्वसृक् शेते अनन्त आसनः विश्वम् आत्मसात्कृत्य च आत्मभूः द्विपरार्धे तु अतिक्रान्ते ब्रह्मणः परमेष्ठिनः तथा प्रकृतयः सप्त कल्पन्ते प्रलयाय वै एष प्राकृतिकः राजन् प्रलयः यत्र लीयते आण्डकोशः तु सङ्गातः विघात उपसादिते पर्जन्यः शतवर्षाणि भूमौ राजन् न वर्षति तदा निरन्नेहि अन्योन्यं भक्षमाणाः क्षुधार्तिताः क्षयं यास्यन्ति शनकैः कालेन उपद्रुता प्रजाः सामुद्रं दैहिकं भौमं रसं सांवर्तकः रविः रश्मिभिः पिबते घोरैः सर्वं नैव विमुञ्चति तथा संवर्तकः वह्निः संकर्षणमुख उत्थितः दहति अनिलवेगोत्तः शून्यान् भूविवरान् अथ उपरि अधः समन्ताच्च शिखाभिः वह्निसूर्ययोः दह्यमानं विभाति अण्डं दग्धगोमयपिण्डवत् ततः प्रचण्डपवनः वर्षाणाम् अधिकं शतं परः सांवर्तकः वाति धूम्रं खं रजसावृतं ततो मेघकुलानि अङ्गचित्रवर्णानि अनेकशः शतं वर्षाणि वर्षन्ति नदन्ति रभसस्वनैः ततः एक उदकं विश्वं ब्रह्माण्डविवर अन्तरं तदा भूमेः गन्धगुणं ग्रसन्ति आप उदप्लवे ग्रस्तगन्धा तु पृथिवी प्रलयत्वाय कल्पते अपां रसम् अतो तेजः
ताः लीयन्ते अत नीरसाः ग्रसते तेजसः रूपं वायुः तद्रहितं तदा लीयते च अनिले तेजः वायोः कं ग्रसते गुणान् स वै विशति कं राजन् ततश्च नवसः गुणं शब्दं ग्रसति भूतादिः नवः तम् अनुलीयते तैजसश्च इन्द्रियाणि अङ्ग देवान् वैकारिकः गुणैः महान् ग्रसति अहङ्कारं गुणाः सत्त्वादेः च तं ग्रसते अव्याकृतं राजन् गुणान् कालेन चोदितं न तस्य काल अवयवैः परिणाम आदयः गुणाः अनादि अनन्तम् अव्यक्तं नित्यं कारणम् अव्ययं न यत्र वाचः न मनः न सत्त्वं तमो रजो वा महत् आदयो अमी न प्राणबुद्धि इन्द्रियदेवता वा न सन्निवेशः खलु लोककल्पः न स्वप्नजाग्रत् न च तत्सुषुप्तं न खं जलं भूः अनिलः अग्निरर्कः संसुप्तवत् शून्यवत् अप्रतर्क्यं तन्मूलभूतं पदम् आमनन्ति लयः प्राकृतिकः हि एष पुरुष अव्यक्तयोः यदा शक्तयः संप्रलीयन्ते विवशाः कालविद्रुताः बुद्धि इन्द्रिय अर्थरूपेण ज्ञानं भाति तदाश्रयं दृश्यत्व अव्यतिरेकाभ्याम् आद्यन्तवत् अवस्तु यत् दीपः चक्षुश्च रूपं च ज्योतिषः न पृथक् भवेत् एवं दीहि कानि मात्राश्च न स्युः अन्यतमात् ऋतात् बुद्धेः जागरणं स्वप्नः सुषुप्तिः इति च उच्यते मायामात्रम् इदं राजन् नानात्वं प्रत्यगात्मनि यथा जलधराः व्योम्नि भवन्ति न भवन्ति च ब्रह्मणि इदं तथा विश्वम् अवयवी उदय अप्ययात् सत्यं हि अवयवः प्रोक्तः सर्व अवयविनाम् इह विना अर्थेन प्रतीयेरन् पटस्य इव अङ्गतन्तवः यत् सामान्यविशेषाभ्याम् उपलभ्येत स भ्रमः अन्योन्य आश्रयात् सर्वम् आद्यन्तवत् अवस्तु यत् विकारः ख्यायमानो अपि प्रत्यगात्मानम् अन्तरा न निरूप्यः अस्ति अणुरपि स्याच्छेत् चित्तसम आत्मवत् न हि सत्यस्य नानात्वम् अविद्वान् यदि मन्यते नानात्वं छिद्रयोः यद्वत् ज्योतिषः वातयोः इव यथा हिरण्यं बहुता समीयते नृभिः क्रियाभिः व्यवहारवत्मसु एवं वचोभिः भगवानदोक्षजः व्याख्यायते लौकिकवैदिकैः जनैः यथा गणः अर्कप्रभवः अर्कदर्शितः हि अर्कांशभूतस्य च चक्षुषः तमः एवं तु अहं बहुगुणः तदीक्षितः ब्रह्म अंशकस्य आत्मनः आत्मबन्धनः गणः यदा अर्कप्रभवः विदीर्यते चक्षुः स्वरूपं रविम् ईक्षते तदा यदा हि अहङ्कार उपाधिः आत्मनः जिज्ञासया नश्यति तर्हि अनुस्मरेत् यदा एवं एतेन विवेकहेतिना मायामय अहङ्करण आत्मबन्धनं चित्वा अच्युतात्म अनुभवः अवतिष्ठते तम् आहुः आत्यन्तिकम् अङ्ग सम्प्लवं नित्यदा सर्वभूतानां ब्रह्मादीनां परन्तप उत्पत्ति प्रलयौ एव एके सूक्ष्मज्ञाः सम्प्रचक्षते कालस्रोतः जवेन आशु क्रियमाणस्य नित्यदा परिणामिनाम् अवस्थाः ताः जन्म प्रलयहेतवः अनादि अन्तवता अनेन कालेन ईश्वरमूर्तिना अवस्थानैव दृश्यन्ते वियति ज्योतिषाम् इव नित्यः नैमितिकश्च एव तथा प्राकृतिकः लयः आत्यन्तिकश्च कथितः कालस्य गतिरीदृशी एता कुरुश्रेष्ठ जगद्विधातुः नारायणस्य अखिलसत्त्वधाम्नः लीलाकथाः ते कथिताः समासतः काष्ण्येन
न अजः अपि अभिदातुमीशः संसारसिन्धुम् अतिदुस्तरम् उत्तितीर्षोः न अन्यप्लवः भगवतः पुरुषोत्तमस्य लीलाकथारसनिवेशनम् अन्तरेण पुंसः भवेत् विविधदुःखदवार्दितस्य पुराणसंहितां एतां ऋषिः नारायणः अव्ययः नारदाय पुराप्राह कृष्णद्वैपायनाय सः स वै मह्यं महाराज भगवान् बादरायणः इमां भागवतीं प्रीतः संहितां वेदसंहिताम् एतां वक्ष्यति असौ सूतः ऋषिभ्यः नैमिषालये दीर्घसत्रे कुरुश्रेष्ठ सम्पृष्टः शौनकादिभिः इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां द्वादशस्कन्धे चतुर्थोऽध्यायः। श्रीहरये नमः। अथ पञ्चमोऽध्यायः। श्रीशुक उवाच अत्र अनुवर्ण्यते अभीक्ष्णं विश्वात्मा भगवान् हरिः यस्य प्रसादजः ब्रह्मा रुद्रक्रोधसमुद्भवः त्वं तु राजन्मरिष्य इति पशुबुद्धिम् इमां जहि न जातः प्राग् अभूतः अद्य देहवत्वं न नङ्क्ष्यसि न भविष्यसि भूत्वा त्वं पुत्रपौत्रादिरूपवान् बीज अंकुरवद्देहादेहे व्यतिरिक्तः यथा अनलः स्वप्ने यथा शिरश्छेदं पञ्चत्वादि आत्मनः स्वयं यस्मात् पश्यति देहस्य तथा आत्मा हि अजः अमरः घटे भिन्ने यथा आकाशः स्यात् यथा पुरा एवं देहे मृते जीवः ब्रह्म सम्पद्यते पुनः मनः सृजति वैदेहान् गुणान् कर्माणि च आत्मनः तन्मनः सृजते माया ततः जीवस्य संसृतिः श्रेयः अधिष्ठानवर्ति अग्निसंयोगः यावद् ईयते ततो दीपस्य दीपत्वम् एवं देहकृतः भवः रजःसत्त्वत्तमो वृत्त्या जायते अथ विनश्यति न तत्र आत्मा स्वयं ज्योतिः यः व्यक्त अव्यक्तयोः परः आकाश इव च आधारः ध्रुवः अनन्तः उपमः ततः एवम् आत्मानम् आत्मस्थम् आत्मना एव अमृष प्रभो बुद्ध्या अनुमानगर्भिण्या वासुदेव अनुचिन्तया चोदितः विप्रवाक्येन न त्वां दक्ष्यति तक्षकः मृत्यवः न उपदक्षन्ति मृत्युम् ईश्वरम् अहं ब्रह्म परं धाम ब्रह्म अहं परं पदम् एवं समीक्षन् न आत्मानम् आत्मनि आधाय निष्कले दशन्तं तक्षकं पादे लेलिहानं विष आननैः न द्रक्ष्यसि शरीरं च विश्वं च पृथक् आत्मनः एतत्ते कथितं तात यथा आत्मा पृष्टवान् नृप हरेः विश्वात्मनः चेष्टां किं भूयः श्रोतुमिच्छसि इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां द्वादशस्कन्धे ब्रह्म उपदेशो नाम पञ्चमोऽध्यायः। श्रीहरये नमः। अथ षष्ठोऽध्यायः। सूत उवाच एतत् निशम्य मुनिना विहितं परीक्षेत् व्यासात्मजेन निखिल आत्मदृशा समेन तत्पादमूलमुपसृत्य न तेन मूर्ध्ना बद्धाञ्जलिः तम् इदम् आह स विष्णुरातः। राजोवाच सिद्धो अस्मि अनुगृहीतो अस्मि भवता करुणात्मना शावितः यच्च मे साक्षात् अनादिनिधनः हरिः न अत्यद्भुतं मन्ये महताम् अच्युत आत्मनाम् अग्नेषु तापतप्तेषु भूतेषु यद् अनुग्रहः पुराणसंहितां एताम् अश्रौष्म भवतः वयं यस्यां खलु उत्तमश्लोकः भगवान् अनुवर्ण्यते भगवंस्तक्षकादिभ्यः मृत्युभ्यः न बिभेमि अहं प्रविष्टः ब्रह्मनिर्वाणम् अभयं दर्शितं त्वया अनुजानीहि मां ब्रह्मन् वाचं यच्छामि अधोक्षजे मुक्तकाम आशयं चेतः प्रवेश्य विसृजामि असून् अज्ञानं न निरस्तं मे ज्ञानविज्ञाननिष्ठया
अज्ञानं च निरस्तं मे ज्ञानविज्ञाननिष्ठया भवता दर्शितं क्षेमं परं भगवतः पदं। सूत उवाच इत्युक्तः तम् अनुज्ञाप्य भगवान् बादरायणिः जगामभिक्षुभिः साकं नरदेवेन पूजितः। परीक्षित अभिराजर्षिः आत्मने आत्मानमात्मना समादाय परं दद्यौ अस्पन्द असो यथा तरुः। प्राक्कूले बर्हिषि आसीनः गङ्गाकूले उदङ्मुखः ब्रह्मभूतः महायोगी निस्सङ्गः छिन्नसंशयः। तक्षकः प्रहितः विप्राः क्रुद्धेन द्विजसूनुना हन्तुकामः नृपं गच्छन् ददर्श पदि कश्यपं तं तर्पयित्वा द्रविणैः निवर्त्य विषहारिणं द्विजरूपप्रतिच्छन्नः कामरूपः अदशत् नृपं। ब्रह्मभूतस्य राजर्षेः देहः अहिगरल अग्निना बभूव भस्मसात् सद्यः पश्यतां सर्वदेहिनां हाहाकारः महानासीत् भुवि खे दिक्षु सर्वतः विस्मिताः हि अभवन् सर्वे देवासुरनरादयः। देवदुन्दुभयः नेदुः गन्धर्व अप्सरसः जगुः ववृषुः पुष्पवर्षाणि विबुधाः साधुवादिनः। जनमेजयः स्वपितरं श्रुत्वा तक्षकभाषितं यथा जुहाव संक्रुद्धः नागान् सत्रे सखद्विजैः सर्पसत्रे समिद्ध अग्नौ दह्यमानान् महा उरगान् दृष्ट्वा इन्द्रं भयसंविघ्नः तक्षकः शरणं ययौ। अपश्यन् तक्षकं तत्र राजा पारीक्षितः द्विजान् उवाच तक्षकः कस्मात् न दह्येत उरग अधमः तं गोपायति राजेन्द्र शक्रः शरणमागतं तेन संस्तब्धितः सर्पः तस्मात् न अग्नौ पतति असौ। पारीक्षित इति श्रुत्वा प्राह ऋत्विज उदारदीः सह इन्द्रः तक्षकः विप्राः न अग्नौ किम् इति पात्यते। तच्छ्रुत्वा आजुहुः विप्राः सह इन्द्रं तक्षकं मखे तक्षक आशु पतस्व इह सह इन्द्रेण मरुद्वता इति ब्रह्म उदित आक्षेपैः स्थानात् इन्द्रः प्रचालितः बभूव सम्भ्रान्तमतिः स विमानः स तक्षकः तं पतन्तं विमानेन सह तक्षकमम्बरात् विलोक्य आङ्गिरसः प्राह राजानं तं बृहस्पतिः न एषा त्वया मनुष्येन्द्र वदमर्हति सर्पराट् अनेन पीतम् अमृतम् अथवा अजरामरः जीवितं मरणं जन्तोः गतिः स्वेन एव कर्मणा। राजन् ततो अन्यः न अन्यस्य प्रदाता सुखदुःखयोः सर्पचौर अग्निविद्युद्भ्यः क्षुद्रव्याधि आदिभिः नृप पञ्चत्वं ऋच्यते जन्तुः भुङ्क्ते आरब्धकर्म तत् तस्मात् सत्रम् इदं राजन् संस्थीयेत आभिचारिकं सर्पाः अनागसः दग्धाः जनैः दिष्टं हि भुज्यते। सूत उवाच इत्युक्तः स तथा इति आह महर्षेः मानयन् वचः सर्पसत्रात् उपरतः पूजयामास वाक्पतिं स एषा विष्णोः महामाया बाध्यया लक्षणायया मुह्यन्ति अस्य एव आत्मभूताः भूतेषु गुणवृत्तिभिः न यत्र दम्भीति अभया विराजिता माया आत्मवादः असकृद आत्मवादिभिः न यद्विवादः विविधः तद् आश्रयः मनश्च संकल्पविकल्पवृत्तिः यत् न यत्र सृज्यं सृजत उभयोः परं श्रेयश्च जीवः त्रिभिः अन्वितस्तु अहं तद् एतत् उत्सादित बाध्यबाधकं निषिध्य च ऊर्मीन् विरमेत स्वयं मुनिः परं पदं वैष्णवमामनन्ति तद् यन्नेति नेति इति अतत् उत्सृच्छवः विसृज्य दौरात्म्य अनन्यसौहृदा हृदा उपगुह्य अवसितं समाहितैः
ते एतद् अधिगच्छन्ति विष्णोः यत्परं पथम् अहं मम इति दौर्जन्यं न येषां देहगेहजम् अतिवादान् तितिक्षेत न अवमन्येत कञ्चन न च इमं देहमाश्रित्य वैरं कुर्वीत केनचित् नमो भगवते तस्मै कृष्णाय अकुण्ठमेधसे यत्पादाम्बुरुहध्यानात् संहिताम् अद्यगाम् इमां शौनक उवाच फैलादिभिः व्यासशिष्यैः वेद आचार्यैः महात्मभिः वेदाश्च कदिदा व्यस्ताः एतत् सौम्य अभिदेहिनः सूत उवाच समाहित आत्मनः ब्रह्मणः परमेष्ठिनः हृदि आकाशभूतनादः वृत्तिरोधात् विभाव्यते यदुपासनया ब्रह्मन् योगिनः मलमात्मनः द्रव्यक्रियाकारकाख्यं दूत्वा यान्ति अपुनर्भवम् ततः अभूत् त्रिविरुद्ध ओङ्कारः यः अव्यक्तप्रभवः स्वराट् यद्लिङ्गः भगवतः ब्रह्मणः परमात्मनः शृणोति य इमं स्फुटं सुप्तश्रोत्रे च शून्यदृक् येन वाक् व्यज्यते यस्य व्यक्तिः आकाशे आत्मनः स्वधाम्नः ब्रह्मणः साक्षात् वाचकः परमात्मनः स सर्वमन्त्र उपनिषद् वेदबीजं सनातनं तस्य हि आसन् त्रयः वर्णाः अकाराद्याः भृगुद्वः धार्यन्ते यैः त्रयः भावाः गुणनाम अर्थवृत्तयः ततः अक्षरसम् आम्नायम् असृजत् भगवान् अजः अन्तस्तः ऊष्म स्वर स्पर्श ह्रस्व दीर्घादिलक्षणं तेन असौ चतुरः वेदान् चतुर्भिः वदनैः विभुः स व्याहृतिकान् स ओङ्कारान् चातुर्होत्र विवक्षया पुत्रान् अध्यापयत्तांस्तु ब्रह्मर्षीन् ब्रह्मकोविदान् ते तु धर्म उपदेष्टारः स्वपुत्रेभ्यः समादिशन् ते परम्परया प्राप्ताः तत्तत् शिष्यैः धृतव्रतैः चतुर्युगेषु अथ व्यस्ताः द्वापरादौ महर्षिभिः क्षीण आयुषः क्षीणसत्त्वान् दुर्मेधान् वीक्ष्य कालतः वेदान् ब्रह्मर्षयः व्यस्यन् हृदि अच्युतचोदिताः अस्मिन्नपि अन्तरे ब्रह्मन् भगवान् लोकभावनः ब्रह्म ईशाद्यैः लोकपालैः याचितः धर्मगुप्तये पराशरात् सत्यवत्याम् अंशकलया विभुः अवतीर्णः महाभाग वेदं चक्रे चतुर्विधं ऋग् अथर्व यजुस्साम्नां राशीन् उद्धृत्य वर्गशः चतस्रः संहिताः चक्रे मन्त्रैः मणिगणा इव तासां सः चतुरः विशिष्यान् उपाहूय महामतिः एकैकां संहितां ब्रह्मन् एकस्मै ददौ विभुः पैलाय संहिताम् आद्यां बहृच आख्याम् उवाचः वैशम्पायन संज्ञाय निगद आख्यं यजुर्गणं साम्नां जैमिनये प्राह तथा छन्दोगसंहिताम् अथर्व आङ्गिरसीं नाम स्वशिष्याय सुमन्तवे पैलः स्वसंहिताम् ऊचे इन्द्रप्रमितये मुनिः बाष्कलाय च सोऽपि आह शिष्येभ्यः संहितां स्वखां चतुर्धाव्यस्य बोध्याय याज्ञवल्क्याय भार्गव पराशराय अग्निमित्रे इन्द्रप्रमितिः आत्मवान् अध्यापयत् संहितां स्वां माण्डूकेयं ऋषिं कविं तस्य शिष्यः देवमित्रः सौबरी आदिभ्य उचिवान् शाकल्यः तत्सुतः स्वां तु पञ्चदाव्यस्य संहितां वात्स्यमुद्गलशालीय गोकल्य शिशिरेषु अदात् जातुकर्ण्यश्च तच्छिष्यः स निरुक्तां स्वसंहितां पलाकपैज वैताळ विरजेभ्यः ददौ मुनिः बाष्कलिः प्रतिशाखाभ्यः बालकिल्याख्यसंहितां चक्रे बालायनिः भज्यः कासारः च एव तां ददुः बहृचा संहिता हि एताः येभिः ब्रह्मर्षिभिः धृताः श्रुत्वा एतच्छन्दसां व्यासं सर्वपापैः प्रमुच्यते वैशम्पायन शिष्या वै चरक अध्वर्यवः अभवन् यच्चेरुः ब्रह्महत्या
अम्हक्षपणं स्वगुरोः व्रतम्। याज्ञवल्क्यश्च तच्छिष्यः आह अहो भगवन् कियत् चरितेन अल्पसाराणां चरिष्ये अहं सुदुश्चरम् इत्युक्तः गुरुरपि आह कुपितः याहि अलं त्वया विप्र अवमन्त्रा शिष्येण मद् अधीतं त्यज आशु इति। देवरातसुतः सः अपि श्रद्धित्वा यजुषां गणम् ततो गतः अथ मुनयः ददृशुः तान् यजुर्गणान्। यजुंषीतिथिरा भूत्वा तल्लोलुपतया आददुः तैत्तरीया इति यजुशाखा आसन् सुपेशलाः। याज्ञवल्क्यः ततो ब्रह्मन् छन्दांसि अधिगवेशयन् गुरोः अविद्यमानानि सूपतस्ते अर्कम् ईश्वरं। याज्ञवल्क्य उवाच ॐ नमो भगवते आदित्याय अखिलजगताम् आत्मस्वरूपेण कालस्वरूपेण चतुर्विधभूतानि निकायानां ब्रह्मादिस्तम्भपर्यन्तानाम् अन्तर्हृदयेषु बहिरपि च आकाश इव उपाधिना अव्यवधीयमानः भवान् एक एव क्षणलव निमेष अवयव उपचित संवत्सरगणेन अपाम् आधान विसर्गाभ्याम् इमां लोकयात्राम् अनुवहति। यद् ऊहा वाव विबुधऋषभ सवितरदः तपति अनुसवनम् अहरहः आम्नाय विधिना उपतिष्ठमानानाम् अखिल दुरित वृजिन बीज अववर्जन भगवतः सम् अभिधीमहि तपनमण्डलं। य इह वाव स्थिरचर निकराणां निज निकेतानां मन इन्द्रिय असुगणान् अनात्मनः स्वयम् आत्मा अन्तर्यामी प्रचोदयति। य एव इमं लोकम् अतिकराळवदन अन्धकारसज्ञा अजगर ग्रह गिलितं मृतकम् इव विचेतनम् अवलोक्य अनुकम्पया परमकारुणिक इच्छया एव उत्थाप्य अहरहः अनुसवनं श्रेयसी स्वधर्म आत्म अवस्थाने प्रवर्तयति। अवनिपतिः इव असाधूनां भयम् उदीरयन् अटति। परितः आशापालैः तत्र तत्र कमलकोश अञ्जलिभिः उपहृत अर्हणः। अतः भगवन्स्तव चरणनलिनयुगलं त्रिभुवनगुरुभिः वन्दितम् अहम् अयातयाम यजुःकाम उपसरामि इति। सूत उवाच एवं स्तुतः स भगवान् वाजिरूपधरः हरिः यजूंषि अयातयामानि मुनये अदात् प्रसादितः। यजुर्भिः अकरोत्शाखा 15 विभुः जगृहुः वाजसन्यः ताः काण्वमाद्यन्दिन आदयः। जैमिनेः सामगस्य आसीत् सुमन्तुः तनयः मुनिः सुन्वांस्तु तत्सुतः ताभ्याम् एकां प्राह संहिताम्। सुकर्मा चापि तच्छिष्यः सामवेदतरोः महान् सहस्र संहिताभेदं चक्रे साम्नां ततो द्विजः हिरण्यनाभः कौसल्यः पौष्यञ्जिः च सुकर्मणः शिष्यौ जगृहुतुः च अन्ये आवन्त्यः ब्रह्मवित्तमः। उदीच्याः सामगाः शिष्याः आसन् 500 वै। पौषञ्जस्य अवन्त्ययोः चापि तांश्च प्राच्यान् प्रचक्षते। लौगाक्षिः माङ्गलिः कुल्यः कुसीदः कुक्षिरेव च। पौष्यञ्जिशिष्याः जगृहुः संहिताः ते 100 कृतः हिरण्यनाभस्य 24 संहिताः। शिष्य ऊचे स्वशिष्येभ्यः शेषा आवन्त्यः आत्मवान् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे वेदशाखा प्रणयनं नाम 6ोऽध्यायः। श्रीहरये नमः। अथ 7मोऽध्यायः। सूत उवाच अथर्ववित् सुमन्तुश्च शिष्यम् अध्यापयत् स्वकां संहितां सः अपि पत्याय वेददर्शाय च उक्तवान्। शौक्ल्यानिः ब्रह्मबलिः मोदोषः
पिप्पलायनिः वेददर्शस्य शिष्याः ते पत्यशिष्यान् अतः शृणु कुमुदः शुनकः ब्रह्मन् जाजलिः चापि अथर्ववित् बभ्रुः शिष्यः अथ अङ्गिरसः सैन्दवायन एव च अधीयेतां संहिते द्वे सावर्णी आद्याः तथा अपरे नक्षत्रकल्पः शान्तिश्च कश्यप अङ्गिरसादयः एते अथर्वण आचार्याः शृणु पौराणिकान् मुने त्रय्यारुणिः कश्यपश्च सावर्णिः अकृतव्रणः वैशम्पायनहारीतौ षड्वै पौराणिकाः इमे अधीयन्ते व्यासशिष्यात् संहितां मत्पितुः मुखात् एकाम् अहम् एतेषां शिष्यः सर्वाः सम् अद्यगां कश्यपः अयं च सावर्णी रामशिष्यः अकृतव्रणः अधीमहि व्यासशिष्यात् चतस्रः मूलसंहिताः पुराणलक्षणं ब्रह्मन् ब्रह्मर्षिभिः निरूपितं शृणुष्व बुद्धिम् आश्रित्य वेदशास्त्र अनुसारतः सर्गः अस्य अथ विसर्गश्च वृत्तिरक्षा अन्तराणि च वंशः वंशानुचरितं संस्थाहेतुः अपाश्रयः दशभिः लक्षणैः युक्तं पुराणं तद्विदः विदुः केचित् पञ्चविधं ब्रह्मन् महद् अल्पव्यवस्थया अव्याकृतगुणक्षोभात् महतः त्रिवृतः अहं भूतमात्रा इन्द्रिय अर्थानां सम्भवः सर्ग उच्यते पुरुष अनुगृहीतानाम् एतेषां वासनामयः विसर्गः अयं समाहारः बीजात् बीजं चराचरम् वृत्तिः भूतानि भूतानां चराणाम् अचराणि च कृताः स्वेन नृणां तत्र कामाच्छोदनया अपि वा रक्षा अच्युत अवतार इह विश्वस्य अनुयुगे युगे तिर्यङ्मर्त्य ऋषि देवेषु हन्यन्ते यैः त्रयीद्विषः मन्वन्तरं मनुः देवाः मनुपुत्राः सुरेश्वरः ऋषयः अंशावतारश्च हरेः षड्विधम् उच्यते राज्ञां ब्रह्मप्रसूतानां वंशः त्रैकालिकः अन्वयः वंशानुचरितं तेषां वृत्तं वंशधराश्च ये नैमित्तिकः प्राकृतिकः नित्य आत्यन्तिकः लयः संस्था इति कविभिः प्रोक्ता चतुर्धा अस्य स्वभावतः हेतुः जीवः अस्य सर्गादेः अविद्याकर्मकारकः यं च अनुशयिनं प्राहुः अव्याकृतम् उत अपरे व्यतिरेक अन्वयः यस्य जगत्स्वप्न सुषुप्तिषु मायामयेषु तद्ब्रह्म जीववृत्तिषु अपाश्रयः पदार्थेषु यथा द्रव्यं सत्मात्रं रूपनामसु बीजादि पञ्चतान्तासु हि अवस्थासु युतायुतं विरमेत यदा चित्तं हित्वा वृत्तित्रयं स्वयं योगेन वा तदा आत्मानं वेद ईहया निवर्तते एवं लक्षणलक्ष्याणि पुराणानि पुराविदः मुनयः 18 प्राहुः क्षुल्लकानि महान्ति च ब्राह्मं पाद्मं वैष्णवं च शैवं लैङ्गं सगारुडं नारदीयं भागवतम् आग्नेयं स्कान्दसंहितं भविष्यं ब्रह्मवैवर्तं मार्कण्डेयं सवामनं वाराहं मात्स्यं कौर्मं च ब्रह्माण्ड आख्यम् इति 3 ब्रह्मन् इदं सम् आख्यातं शाखा प्रणयनं मुनेः शिष्य प्रशिष्याणां ब्रह्मतेजः विवर्धनम् इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां 12 स्कन्धे 7मोऽध्यायः। श्रीहरये नमः। अथ 8मोऽध्यायः। शौनक उवाच सूत जीव चिरं साधो वद नः वदतां वर तमसि अपारे भ्रमतां नृणां त्वं पारदर्शनः आहुः चिरायुषं ऋषिं मार्कण्डतनयं जनाः यः कल्पान्ते उर्वरितः येन ग्रस्तम् इदं जगत् स वा अस्मत्कुल उत्पन्नः कल्पे अस्मिन् भार्गवऋषभः न एव अधुनापि भूतानां सम्प्लवः कोऽपि जायते एक एव अर्णवे ब्राह्म्यन् ददर्श पुरुषं किल वटपत्रपुटे तोकं शयानं
तु एकम् अद्भुतम् एष नरसंशयः भूयान् सूत कौतूहलं यतः तं नः छिन्दी महायोगिन् पुराणेषु अपि सम्मतः। सूत उवाच प्रश्नः त्वया महर्षेः अयं कृतः लोकभ्रम अपहः नारायणकथा यत्र गीता कलिमल अपहा प्राप्त द्विजातिसंस्कारः मार्कण्डेयः पितुः क्रमात् छन्दांसि अधीत्य धर्मेण तपस्वाध्यायसंयुतः बृहद्व्रतधरः शान्तः जटिलः वल्कल अम्बरः बिभ्रत्कमण्डलुं दण्डम् उपवीतं स मेखलं कृष्णाजिनं स अक्षसूत्रं कुशांश्च नियमरुद्धये अग्नि अर्क गुरु विप्र आत्मसु अर्चयन् सन्ध्ययोः हरिम् सायं प्रातः स गुरवे बैठ्यम् आहृत्य वाग्यतः बुभुजे गुरु अनुज्ञातः सकृत् न चेत् उपोषितः एवं तपस्वाध्यायपरः वर्षाणाम् अयुतायुतम् आराधयन् हृषीकेशं जिज्ञे मृत्युं सुदुर्जयं ब्रह्मा भृगुः भवः दक्षः ब्रह्मपुत्राश्च ये परे नृदेव पितृभूतानि तेन आसन् अतिविस्मिताः इत्थं बृहद्व्रतधरः तपस्वाध्यायसंयमैः दद्यौ अदोक्षजं योगी ध्वस्तक्लेश अन्तरात्मना तस्य एवं युञ्जतः चित्तं महायोगेन योगिनः व्यतीयाय महान् कालः मन्वन्तरषडात्मकः एतत् पुरन्दरः ज्ञात्वा सप्तमे अस्मिन् किल अन्तरे तपो विशङ्कितः ब्रह्मन् आरेभे तद्विघातनं गन्धर्व अप्सरसः कामं वसन्तमलयानिलौ मुनये प्रेषयामास रजस्तोकमदौ तथा ते वै तद् आश्रमं जग्मुः हिमाद्रेः पार्श्व उत्तरे पुष्पभद्रा नदी यत्र चित्राख्या च शिला विभो तत्र आश्रमपदं पुण्यं पुण्यद्रुमलता अंचितं पुण्यद्विजकुल आकीर्णं पुण्य अमलजलाशयं मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितं मत्तबर्हिनटाटोपं मत्तद्विजकुल आकुलं वायुः प्रविष्टः आदाय हिमनिर्जरशिखरान् सुमनोभिः परिष्वक्तः भवौ उत्थम्बयन् स्मरम् उद्यच्छन्द्रनिशावक्त्रः प्रवालस्तबक आलिभिः उद्यच्छन्द्रनिशावक्त्रः प्रवालस्तबक अलिभिः गोपद्रुमलताजालैः तत्र आसीत् कुसुमाकरः अन्वीयमानः गन्धर्वैः गीतवादित्रयूतकैः अदृश्यत आत्तचाप इषु स्वः स्त्रीयूतपतिः स्मरः हुत्वा अग्निं समुपासीनं ददृः शक्रकिङ्कराः मीलिताक्षं दुरादर्शं मूर्तिमन्तम् इव अनलं ननृतुः तस्य पुरतः स्त्रियः अथ गायकाः जगुः मृदङ्गवीणापणवैः वाद्यं चक्रुः मनोरमं सन्ददे अस्त्रं स्वधनुषि कामः पञ्चमुखं तदा मधुः मनोः रजस्तोकः इन्द्रभृत्याः व्यकम्पयन् क्रीडन्त्याः पुञ्जिकस्थल्याः कन्दुकैः स्तनगौरवात् भृशम् उद्विग्नमध्यायाः केशविस्रंसितस्रजः इतस्ततः भ्रमदृष्टेः चलन्त्याः अनुकन्दुकं वायुः जहार तद्वासः सूक्ष्मं त्रिटितमेकलं विससर्ज तदा बाणं मत्वा तं स्वजितं स्मरः सर्वं तत्र अभवत् मोघम् अनीशस्य यथा उद्यमः ते इत्थम् अपकुर्वन्तः मुनेः तत्तेजसा मुने दह्यमानाः निववृतुः प्रबोध्य अहिमिव अर्भकाः इति इन्द्र अनुचरैः ब्रह्मन् दर्शितः अपि महामुनिः यन्न अगात् अहमः भावं न तच्चित्रं महत्सु हि दृष्ट्वा विस्तेजसं कामं स गणं भगवान् स्वराट् श्रुत्वा अनुभावं ब्रह्मर्षेः विस्मयं समगात्परं तस्य एवं युञ्जतः चित्तं तपस्वाध्यायसंयमैः अनुग्रहाय आविरासीत् नरनारायणः हरिः
तौ शुक्लकृष्णौ नवकञ्जलोचनौ चतुर्भुजौ रौरववल्कल अम्बरौ पवित्रपाणि उपवीतकं त्रिवृत् कमण्डलुं दण्डं रुजुं च वैष्णवं पद्म अक्षमालाम् उत जन्तुमार्जनं वेदं च साक्षात् तप एव रूपिणौ तडित् वर्णपिशङ्गरोचिषा प्रांशुददानौ विबुधऋषभ अर्चितौ ते वै भगवतः रूपे नरनारायणौ ऋषि दृष्ट्वा उत्थाय आदरेण उच्चैः ननाम अङ्गेन दण्डवत् सः तत्सन्दर्शन आनन्द निर्वृत आत्म इन्द्रिय आशयः हृष्टरोमा अश्रुपूर्ण अक्षः न सेहे तावद् उदीक्षितुम् उत्थाय प्राञ्जलिः प्रह्वः औत्सुक्यात् आश्लिष्यन् इव नमो नम इति आशानौ बभाषे गद्गदाक्षरः तयोः आसनम् आदाय पादयोः अवनिज्य च अर्कणेन अनुलेपेन धूपमाल्यैः अपूजयत् सुखम् आसीनमासीनौ प्रसाद अभिमुखौ मुनि पुनः आनम्य पादाभ्यां गरिष्ठौ इदम् अब्रवीत् मार्कण्डेय उवाच किं वर्ण्यते तव विभो यदुदीरितः असुः संस्पन्दते तम् अनुवाङ्मन इन्द्रियाणि स्पन्दन्ति वै तनुभृताम् अज शर्वयोः च स्वस्य अपि अतापि भजताम् असि भावबन्धुः मूर्ति इमे भगवतः भगवन् त्रिलोक्याः क्षेमाय तापविरमाय च मृत्युजित्यै नानाविवर्ष्यावितुम् अन्यतनूः यथा इदं सृष्ट्वा पुनः ग्रससि सर्वम् इव ऊर्णनाभिः तस्य अवितुः स्थिरचर ईशितुः अङ्घ्रिमूलं यत्तं न कर्मगुणकालरुजः स्पृशन्ति यद्वै स्तुवन्ति नीनमन्ति यजन्ति अभीक्ष्णं ध्यायन्ति वेदहृदयाः मुनयः तद आप्त्यै न अन्यं तव अङ्घ्रि उपनयात् अपवर्गमूर्तेः क्षेमं जनस्य परितः बिय ईश विद्मः ब्रह्मा बिभेति अलं मतः द्विपरार्धधिष्ण्यः कालस्य ते किमुत तत्कृतभौतिकानां तद्वै भजामि ऋतधियः तव पादमूलं हित्वा इदम् आत्मच्छदी च आत्मगुरोः परस्य देहादि अर्थम् असत् अन्यम् अभिज्ञमात्रं विन्देत ते तर्हि सर्वमनीषित अर्थं सत्वं रजस्तम इतीश तव आत्मबन्धो मायामयाः स्थितिलय उदयहेतवः अस्य लीलाधृता यदपि सत्वमयी प्रशान्त्यै न अन्ये नृणां व्यसनमोहभियश्च याभ्यां तस्मात् तव इह भगवन् अत तावकानां शुक्लां तनुं स्वदयितां कुशलाः भजन्ति यत्सात्वताः पुरुषरूपम् उशन्ति सत्वं लोकः यतः अभयम् उत आत्मसुखं न च अन्यत् तस्मै नमो भगवते पुरुषाय भूम्ने विश्वाय विश्वगुरवे परदेवतायै नारायणाय ऋषये च नरोत्तमाय हंसाय संयतगिरे निगम ईश्वराय यं वै न वेद वितत अक्षपतैः भ्रमद्दीः सन्तं स्वकेषु असुषु हृदि अपि दृक्पतेषु तन्मायया आवृतमतिः स ऊयेव साक्षात् आद्यः तव अखिलगुरोः उपसाद्य वेदं यद्दर्शनं निगम आत्मरः प्रकाशं मुह्यन्ति यत्र कवयः अजपराः यतन्तः तं सर्ववादविषयप्रतिरूपशीलं वन्दे महापुरुषम् आत्मनिगूढबोधम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे 8मोऽध्यायः। श्रीहरये नमः। अथ 9मोऽध्यायः। सूत उवाच संस्तुतः भगवन् इत्थं मार्कण्डेयेन धीमता नारायणः नरसकः प्रीतः आह भृगुद्वहं श्रीभगवानुवाच भो ब्रह्मर्षिवर्य असि सिद्धः आत्मसमाधिना मयि भक्त्या अनपायिन्या तपः स्वाध्याय संयमैः वयं ते परितुष्टाः स्म त्वद्ब्रह्मव्रतचर्यया वरं प्रति च भद्रं ते वरदेशात् अभीप्सितं
ऋषिरुवाच जितं ते देवदेवेश प्रपन्न आर्तिहर अच्युत वरेण एतावता अलं नः यद्भवान् सम् अदृश्यत गृहीत्वा अज आदयः यस्य श्रीमत्पादाब्जदर्शनं मनसा योगपक्वेन स भवान् मे अच्छ गोचरः अथापि अम्बुजपत्राक्ष पुण्यश्लोकशिखामणे द्रक्षे मायां यया लोकः स पालः वेद सद्विदाम् सूत उवाच इति ईडितः अर्चितः कामं ऋषिणा भगवान्मुने तथा इति स स्मयन् प्रागात् बदरी आश्रमम् ईश्वरः तमेव चिन्तयन् अर्थं ऋषिः स्व आश्रम एव सः वसन् अग्नि अर्क सोम अम्बु पू वायु वियत् आत्मसो ध्यायन् सर्वत्र च हरिं भावद्रव्यैः अपूजयत् क्वचित् पूजां विसस्मार प्रेम प्रसर संप्लुतः तस्य एकदा भृगुश्रेष्ठ पुष्पभद्रातटे मुनेः उपासीनस्य सन्ध्यायां ब्रह्मन् वायुः अभूत् महान् तं चण्डशब्दं समुदीरयन्तं बलाहकान् भवन् कराळाः अट्टस्तविष्टा मुमुचुः तडिद्भिः स्वनन्तः उच्चैः अभिवर्षधाराः ततो व्यदृश्यन्त चतुस्समुद्राः समन्ततः श्मातलम् अग्रसन्तः समीरवेग ऊर्मिभिः उग्रनख्र महाभय आवर्तगभीरघोषाः अन्तर्बहिश्च अद्भिः अतिद्युभिः करैः शतकृदाभिः उपतापितं जगत् चतुर्विधं वीक्ष्य सः आत्मना मुनिः जलाप्लुतां श्मां विमनाहासम् अत्रसत् तस्य एवं मुदीक्षत ऊर्मिभीषणः प्रभञ्जन आगूर्णित वारि महार्णवः आपूर्यमाणः वर्षद्भिः अम्बुदैः क्ष्माम् अपि अदात् द्वीपवर्षाद्रिभिः समं सक्ष्मा अन्तरिक्षं स दिवं सभागणं त्रैलोक्यमासीत् सह दिग्भिः आप्लुतं स एक एव उर्वरितः महामुनिः बभ्राम विक्षिप्य जड अन्धवत् क्षुत्रुपरीतः मकरैः तिमिङ्गिलैः उपद्रुतः वीचि नभस्वता हतः तमसि अपारे पतितः भ्रमन् दिशः न वेद कं गां च परिश्रमयीषितः क्वचित् गतः महावर्ते तरलैः ताडितः क्वचित् यादोभिः भक्ष्यते क्वापि स्वयम् अन्योन्यगातिभिः क्वचित् शोकं क्वचित् मोहं क्वचित् दुःखं सुखं भयं क्वचित् मृत्युम् अवाप्नोति व्याधि आदिभिः उत अर्दितः अयुतवर्षाणां सहस्राणि शतानि च व्यतीयुः भ्रमतः तस्मिन् विष्णुमाया आवृत आत्मनः स कदाचित् भ्रमन् तस्मिन् पृथिव्याः ककुदिद्विजः न्यग्रोधपोतं ददृशे फलपल्लवशोभितं प्रगात् उत्तरस्यां शाखायां प्रागुत्तरस्यां शाखायां तस्यापि ददृशे शिशुं शयानं पर्णपुटके ग्रसन्तं प्रभयात्तमः महामरकतश्यामं श्रीमद्वदनपङ्कजं कम्बुग्रीवं महाउरस्कं सुनासं सुन्दरभ्रुवं श्वास एजत् अलक आबातं कम्बुश्रीकर्णदाडिमं विद्रुम अधर बासा ईशत् शोणायित सुधास्मितं पद्मगर्भ अरुण अपाङ्गं हृद्यहास अवलोकनं श्वास एजत् विलसन् विघ्न निम्ननाभिदल उदरं चारु अङ्गुलिभ्यां पाणिभ्याम् उन्नीय चरणाम्बुजं मुखे निधाय विप्रेन्द्रः धयन्तं वीक्ष्य विस्मितः तद्दर्शनाद्वीतपरिश्रमः मुदा उत्फुल्लहृत्पद्मविलोचन अम्बुजः प्रकृष्टरोमाद्भुतभावशङ्कितः प्रष्टुं पुरस्तं प्रससार बालकं तावत् शिशोः वैश्वसितेन भार्गवः सः शरीरं मशकः यथा अविशत् तत्रापि अधः न्यस्तम् अचष्टकृष्णशः यथा पुरा मुह्यत् अतीव विस्मितः कं रोदसी भगणम्
अद्रिसागरान् द्वीपान् सवर्षान् ककुभः सुर असुरान् वनानि देशान् सरितः पुर आकरान् केटान् व्रजान् आश्रमवर्णवृत्तयः महान्ति भूतानि अथ भौतिकानि असौ कालं च नानायुगकल्पकल्पनं यत्किञ्चिदन्यत् व्यवहारकारणं ददर्श विश्वं सत् इव अवभासितं हिमालयं पुष्पमहां च तां नदीं निज आश्रमं तत्र ऋषीन् अपश्यत् विश्वं विपश्यत् श्वसितात् शिशोः बहिः निरस्तः न्यपतत् लय अब्दौ तस्मिन् पृथिव्याः ककुदी प्ररूढं पटं च तत्पर्णपुटे शयानं तोक्कं च तत्प्रेम सुधास्मितेन निरीचितः अपाङ्गनिरीक्षणेन अथ तं बालकं वीक्ष्य नेत्राभ्यां दिष्टितं हृदि अभ्ययात् अतिसङ्क्लिष्टः परिष्वक्तुम् अदोक्षजं तावत् स भगवान् साक्षात् योगाधीशः गुहाशयः अन्तर्ददे ऋषेः सद्यः यथा इह अनीशनिर्मिता तम् अनु अथ भटः ब्रह्मन् सलिलं लोकसम्प्लवः हिरोदायी क्षणात् अस्य स्व आश्रमे पूर्ववत् स्थितः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12 स्कन्धे मायादर्शनं नाम 9मोऽध्यायः। श्रीहरये नमः। अथ 10मोऽध्यायः। सूत उवाच स एवम् अनुभूय इदं नारायण विनिर्मितं वैभवं योगमायायाः तमेव शरणं ययौ। मार्कण्डेय उवाच प्रपन्नो अस्मि अङ्घ्रिमूलं ते प्रपन्न अभयदं हरे यन्माययापि विबुधाः मुह्यन्ति ज्ञानकाशया। सूत उवाच तमेवं निवृत्त आत्मानं वृषेण दिवि पर्यटन् रुद्राण्या भगवान् रुद्रः ददर्श स्वगणैः वृतः। अथ उमा तं ऋषिं वीक्ष्य गिरिशं सम् अभाषत पश्य इमं भगवन् विप्रं निवृत्त आत्म इन्द्रिय आशयं निवृत्त उदजशव्रातं वाथ अपाये यथा अर्णवं कुरु अस्य तपसः साक्षात् संसिद्धिं सिद्धिदः भवान्। श्रीभगवानुवाच न एव इच्छति आशिषः क्वापि ब्रह्मर्षिः मोक्षमपि उत भक्तिं परां भगवती लब्धवान् पुरुषे अव्यये अथापि संवदिष्यामः भवानी एतेन साधुना अयं हि परमः लाभः नॄणां साधुसमागमः। सूत उवाच इत्युक्त्वा तम् उपेयाय भगवान् स सतां गतिः ईशानः सर्वविद्यानाम् ईश्वरः सर्वदेहिनां तयोः आगमनं साक्षात् ईशयोः जगदात्मनोः न वेद रुद्धदिवृत्तिः आत्मानं विश्वमेव च। भगवान् तदभिज्ञाय गिरिशः योगमायया आविशत् तद्गुहाकाशं वायुः छिद्रमिव ईश्वरः आत्मनि अपि शिवं प्राप्तं तडित्पिङ्गजटाधरं त्रयक्षं दशभुजं प्रांशुम् उद्यन्तम् इव भास्करं व्याघ्रचर्म अम्बरधरं शूलखट्वाङ्गचर्मभिः अक्षमालाढमरुक कपाल असीधनुः सह बिभ्राणं सहसा भातं विचक्ष्य हृदि विस्मितः किमिदं कुत एव इति समाधेः विरतः मुनिः नेत्रे उन्मील्य ददृशे स गणं स उमया आगतं रुद्रं त्रिलोक एकगुरुं ननाम शिरसा मुनिः तस्मै सपर्यां व्यददात् सगणाय सह उमया स्वागत आसनपाद्य अर्घ्य गन्धस्रक् धूपदीपकैः आह च आत्मानुभावेन पूर्णकामस्य ते विभो करवाम किम् ईशान येन इदं निर्वृतं जगत् नमः शिवाय शान्ताय सत्वाय प्रमृडाय च रजोजुषे अपि अघोराय नमस्तुभ्यं तमोजुषे। सूत उवाच एवं स्तुतः स भगवान् आदिदेवः सताङ्गदिः परितुष्टः प्रसन्न आत्मा प्रहसन्तम् अभाषत। श्रीभगवानुवाच वरं वृणीष्व नः कामं वरद ईशाः वयं त्रयः अमोघं दर्शनं येषां मर्त्यः यद्विन्दते अमृतं ब्राह्मणाः साधवः शान्ताः निस्सङ्गाः भूतवत्सलाः एकान्तभक्ताः अस्मासु निर्वैराः समदर्शिनः स लोकाः लोकपालाः तान् वदन्ति अर्चन्ति उपासते अहं च भगवान् ब्रह्मा स्वयं च हरिः ईश्वरः न ते मयि अच्युते अजे च
विदाम् अणु अपि चर्चते न आत्मनश्च जनस्यापि तद्युष्मान् वयम् ईमहि न हि अम्मयानि तीर्थानि न देवाः चेतन उज्जिताः ते पुनन्ति उरुकालेन यूयं दर्शनमात्रतः ब्राह्मणेभ्यः नमस्यामः ये अस्मद्रूपं त्रयीमयं बिभ्रति आत्मसमाधान तपस्वाध्याय संयमैः श्रवणाद्दर्शनात् वापि महापातकिनः अपि वः शुद्ध्येरन् अन्त्यजाः च अपि किमु सम्भाषणादिभिः। सूत उवाच इति चन्द्रललामस्य धर्मगुह्य उपबृंहितं वचः अमृतायनं ऋषिः न अतृप्यत् कर्णयोः पिबन् सचिरं मायया विष्णोः भ्रामितः कर्षितः भृशं शिववाक अमृतध्वस्तक्लेशपुञ्जः तम् अब्रवीत्। ऋषिरुवाच अहो ईश्वरलीला इयं दुर्विभाव्या शरीरिणा यन्नमन्ति ईशितव्यानि स्तुवन्ति जगदीश्वराः धर्मं ग्राहयितुं प्रायः प्रवक्तारश्च देहिनाम् आचरन्ति अनुमोदन्ते क्रियमाणं स्तुवन्ति च न एतावता भगवतः स्वमायामयवृत्तिभिः न दुष्येत अनुभावः तैः मायिनः कुहकं यथा सृष्ट्वा इदं मनसा विश्वम् आत्मना अनुप्रविश्य यः गुणैः कुर्वद्भिः आभाति कर्ता इव स्वप्नदृक् यथा तस्मै नमो भगवते त्रिगुणाय गुणात्मने कैवल्य अद्वितीयाय गुरवे ब्रह्ममूर्तये कं वृणेनु परं भूमन् वरं त्वद्वरदर्शनात् यद्दर्शनात् पूर्णकामः सत्यकामः पुमान् भवेत् वरम् एकं वृणे अथापि पूर्णात् काम अभिवर्षणात् भगवती अच्युतां भक्तिं तत्परेषु तथा त्वयि। सूत उवाच इति अर्चितः अभिष्टुतः च मुनिना सूक्तया गिरा तमाह भगवान् शर्वया च अभिनन्दितः कामः महर्षे सर्वः अयं भक्तिमान् त्वम् अधोक्षजे आकल्प अन्तात् यशः पुण्यम् अजरामरता तथा ज्ञानं त्रैकालिकं ब्रह्मन् विज्ञानं च विरक्तिमत् ब्रह्मवर्चस्विनः भूयात् पुराण आचार्यता अस्तु ते। सूत उवाच एवं वरान् स मुनये दत्त्वा अगात् त्रयच्छ ईश्वरः देव्यै तत्कर्म कथयन् अनुभूतं पुरा अमुना सः अपि अवाप्तमहायोग महिमा भार्गवोत्तमः विचरन्ति अधुना अपि अद्दा हरौ एकान्ततां गतः अनुवर्णितं एतत्ते मार्कण्डेयस्य धीमतः अनुभूतं भगवतः माया वैभवम् अद्भुतम् एतत् केचित् अविद्वांसः माया संसृतिम् आत्मनः अनादि आवर्तितं नृणां कदाचित्खं प्रचक्षते य एवमेतद्भृगुवर्यवर्णितं रताङ्गपाणेः अनुभावभावितं संश्रावयेत् संशृणुयात् तौ उभौ तयोः न कर्माशय संसृतिः भवेत्। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां 12स्कन्धे 10मोऽध्यायः। श्रीहरये नमः। अथ 11ओऽध्यायः। शौनक उवाच अथ इमम् अर्थं पृच्छामः भवन्तं बहुवित्तमं समस्ततन्त्रराद्धान्ते भवान् भागवततत्त्ववित् तान्त्रिकाः परिचर्यायां केवलस्य श्रियपतेः अङ्ग उपाङ्ग आयुध आकल्पं कल्पयन्ति यथा च यैः तन्नः वर्णय भद्रं ते क्रियायोगं बुभुत्सतां येन क्रियानैपुणेन मर्त्यः यायात् अमर्त्यताम्। सूत उवाच नमस्कृत्य गुरून् वच्चे विभूतिः वैष्णवीः अपि या प्रोक्ताः वेदतन्त्राभ्याम् आचार्यैः पद्मजादिभिः माया आद्यैः नवभिः तत्त्वैः स विकारमयः विराट् निर्मितः दृश्यते यत्र स चित्के भुवनत्रयम् एतद्वै पौरुषं रूपं भूपादौ द्यौः शिरः नभः नाभिः सूर्य अक्षिणी नासे वायुः कर्णौ दिशप्रभोः
प्रजापतिः प्रजननम् अपानः मृत्युः ईशितुः तद्बाहवः लोकपालाः मनः चन्द्रः भ्रुवौ यमः लज्जा उत्तरः अधरः लोभः दन्ताः ज्योत्स्ना स्मयः भ्रमः रोमाणि भूरुहाः भूम्नः मेघाः पुरुषमूर्धजाः यावान् अयं वै पुरुषः यावत्याः संस्थया मितः तावान् असौ अपि महापुरुषः लोकसंस्थया कौस्तुभव्यपदेशेन स्व आत्मज्योतिः बिभर्ति अजः तत्प्रभा व्यापिनी साक्षात् श्रीवत्सम् उरसा विभुः स्वमायां वनमाला आख्यां नानागुणमयीं ददत् वासः छन्दोमयं पीतं ब्रह्मसूत्रं त्रिवृत् स्वरं बिभर्ति साङ्ख्यं योगं च देवः मकरकुण्डले मौलिं पद पारमेष्यं सर्वलोक अभयंकरम् अव्याकृतम् अनन्त आख्यम् आसनं यद् अधिष्ठितः धर्मज्ञानादिभिः युक्तं सत्वं पद्मम् इह उच्यते ओजस्सहोबलयुतं मुख्यतत्त्वं गदां ददत् अपां तत्त्वं धरवरं तेजः तत्त्वं सुदर्शनं नभो निभं नभस्तत्त्वम् असिं चर्म तमोमयं कालरूपं धनुषाङ्गं तथा कर्ममय इषुधिम् इन्द्रियाणि शरानाहुः आकूतिः अस्य चन्दनं तन्मात्राणि अस्य अभिव्यक्तिं मुद्रया अर्थक्रियात्मका मण्डलं देवयजनं दीक्षा संस्कार आत्मनः परिचर्या भगवतः आत्मनः दुरिदक्षयः भगवान् भगद शब्द अर्थं लीला कमलम् उद्वहन् धर्मं यशश्च भगवान् चामर व्यजने अभजत् आतपत्रं तु वैकुण्ठं द्विजाः धाम अकुतोभयं त्रिवृद्वेदः सुपर्णाख्यः यज्ञं वहति पूरुषम् अनपायिनी भगवती श्रीः साक्षात् आत्मनः हरेः विश्वक्सेनः तन्त्रमूर्तिः विदितः पार्षद अधिपः नन्दादयः अष्टौ द्वास्ताः च ते अणिमाद्याः हरेः गुणाः वासुदेवः सङ्कर्षणः प्रद्युम्नः पुरुषः स्वयम् अनिरुद्ध इति ब्रह्मन् मूर्तिव्यूहः अभिधीयते स विश्वः तैजसः प्राज्ञः तुरीय इति वृत्तिभिः अर्थेन्द्रिय आशयज्ञानैः भगवान् परिभाव्यते अंग उपांग आयुध आकल्पैः भगवान् तच्चतुष्टयं बिभर्ति स्म चतुर्मूर्तिः भगवान् हरिरीश्वरः द्विजऋषभ स एष ब्रह्मयोनिः स्वयं दृक् स्वमहिमा परिपूर्णः मायया च स्वया एतत् सृजति हरति पाति अत्ति आख्यया अनावृत अच्छोः विवृत्त इव निरुक्तः तत्परैः आत्मलभ्यः श्रीकृष्णकृष्णसख वृष्णिर्षभः अवनिदृक् राजन्यवंशदहन अनपवर्गवीर्य गोविन्द गोपवनिता व्रजभृत्यगीत तीर्थश्रवः श्रवणमङ्गल पाहि भृत्यान् य इदं कल्य उत्थाय महापुरुषलक्षणं तच्चित्तः प्रयतः जप्त्वा ब्रह्मवेद गुहाशयम् शौनक उवाच शुकः यदाह भगवान् विष्णुराताय शृण्वते सौरः गणः मासी नानावसति सप्तकः तेषां नामानि कर्माणि संयुक्तानामधीश्वरैः ब्रूहीनः शब्ददानानां व्यूहं सूर्यात्मनः हरेः सूत उवाच अनादि अविद्यया विष्णोः आत्मनः सर्वदेहिनां निर्मितः लोकतन्त्रः अयं लोकेषु परिवर्तते एक एव हि लोकानां सूर्यः आत्मा आदिकृत् हरिः सर्ववेदक्रियामूलं ऋषिभिः बहुधा उदितः कालः देशः क्रियाकर्ता करणं कार्यम् आगमः द्रव्यं फलम् इति ब्रह्मन् नवदा उक्तः अजया हरिः मधु आदिषु द्वादशसु भगवान् कालरूपदृक् लोकतन्त्राय चरति पृथक् द्वादशभिः गणैः दाता कृतस्थली हेतिः वासुकी रथकृत् मुने
पुलस्त्यः तुम्बुरुः इति मधुमासं नयन्ति अमी अर्यमा पुलकः अतौजाः प्रहेतिः पुञ्जकस्थली नारदः कच्छनीरश्च नयन्ति इमे स्म माधवं मित्र अत्रिः पौरुषेयः अथ तक्षकः मेनका हहाः रथस्वन इति हि एते शुक्रमासं नयन्ति अमी वसिष्ठः वरुणः रम्भा सहजन्यः तथा हुहुः शुक्रः चित्रस्वनश्चैव शुचिमासं नयन्ति अमी इन्द्रः विश्वावसुः श्रोता एलपत्रः तथा अङ्गिराः प्रम्लोचा राक्षसः वर्यः नभो मासं नयन्ति अमी विवस्वान् उग्रसेनश्च व्याघ्रः आसारणः भृगुः अनुम्लोचा शङ्खपालः नभस्य आख्यं नयन्ति अमी पूषा धनञ्जयः वातः सुषेणः सुरुचिः तथा घृदाची गौतमश्च इति तपोमासं नयन्ति अमी क्रतुः वर्षा भरद्वाजः पर्जन्यः सेनजित् तथा विश्वः ऐरावतश्च एव तपसि आख्यं नयन्ति अमी अथ अंशुः कश्यपः तार्क्ष्यः ऋतसेनः तथा उर्वशी विद्युच्छत्रुः महाशङ्कः सहोमासं नयन्ति अमी भगः स्फूर्जः अरिष्टनेमिः ऊर्णः आयुश्च पञ्चमः कर्कोटकः पूर्वचित्तिः पुष्यमासं नयन्ति अमी त्वष्टा रुचिकतनयः कम्बलश्च तिलोत्तमा ब्रह्मापेतः अथ शतजित् धृतराष्ट्रः इशम्बराः विष्णुः अश्वतरः रम्भा सूर्यवर्चाः च सत्यजित् विश्वामित्रः मकापेत ऊर्जमासं नयन्ति अमी एता भगवतः विष्णोः आदित्यस्य विभूतयः स्मरतां सन्ध्ययोः नृणां हरन्ति अम्हः दिने दिने द्वादशासु अपि मासेषु देवौ असौ षड्भिः अस्य वै चरन् समन्तात् तनुते परत्र इह च सन्मथिं साम ऋक् यजुभिः तल्लिङ्गैः ऋषयः संस्तुवन्ति अमुं गन्धर्वाः तं प्रगायन्ति नृत्यन्ति अप्सरसः अग्रतः उन्नह्यन्ति रथं नागाः ग्रामण्यः रथयोजकाः चोदयन्ति रथं पृष्ठे नैऋताः बलशालिनः बालकिल्याः सहस्राणि षष्टि ब्रह्मर्षयः अमलाः पुरतः अभिमुखं यान्ति स्तुवन्ति स्तुतिभिः विमुम् एवं हि अनादिनिधनः भगवान् हरिः ईश्वरः कल्पे कल्पे स्वम् आत्मानं व्यूह्य लोकान् अवति अजः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धे आदित्यव्यूहविवरणं नाम एकादशोऽध्यायः। श्रीहरये नमः। अथ द्वादशोऽध्यायः। सूत उवाच नमो धर्माय महते नमः कृष्णाय वेदसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वच्चे सनातनान् एतद्वः कथितं विप्राः विष्णोः चरितमद्भुतं भवद्भिः यदहं पृष्टः नराणां पुरुष उचितम् अत्र संकीर्तितः साक्षात् सर्वपापहरो हरिः नारायणः ऋषिकेशः भगवान् सात्वतां पतिः अत्र ब्रह्म परं गुह्यं जगतः प्रभव अप्ययं ज्ञानं च तद् उपाख्यानं प्रोक्तं विज्ञानसंयुतं भक्तियोगः सम् आख्यातः वैराग्यं च तद् आश्रयं पारीक्षितम् उपाख्यानं नारदाख्यानमेव च प्रायोपवेशः राजर्षेः विप्रशापात् परीक्षितः शुक्रस्य ब्रह्मऋषभस्य संवादश्च परीक्षितः योगधारणया उत्क्रान्तिः संवादः नारद अजयोः अवतार अनुगीतं च सर्गप्रादानिकः अग्रतः विदुर उद्धव संवादः शत्रुमैत्रेययोः ततः पुराणसंहिता प्रश्नः महापुरुष संस्थितिः ततः प्राकृतिकः सर्गः सप्त वैकृतिकाश्च ये ततो ब्रह्माण्डसम्भूतिः वैराजः पुरुषः यतः कालस्य स्थूलसूक्ष्मस्य गतिः पद्मसमुद्भवः
उद्धरणे अम्बोदेः हिरण्याक्ष वदः यथा ऊर्ध्वतिर्यक् अवाक्सर्गः रुद्रसर्गः तथैव च अर्धनारीनरस्य अथ यतः स्वायम्भुवः मनुः शतरूपा च या स्त्रीणाम् आद्या प्रकृतिः उत्तमा सन्तानः धर्मपत्नीनां कर्दमस्य प्रजापतेः अवतारः भगवतः कपिलस्य महात्मनः देवहूत्याश्च संवादः कपिलेन च धीमता नवब्रह्मसमुत्पत्तिः दक्षयज्ञविनाशनं ध्रुवस्य चरितं पश्चात् पृतोः प्राचीनबर्हिषः नारदस्य च संवादः ततः प्रयव्रतं द्विजाः नाभेः ततो अनुचरितं ऋषभस्य भरतस्य च द्वीपवर्षसमुद्राणां गिरिनदी उपवर्णनं ज्योतिश्चक्रस्य संस्थानं पातालनरकस्थितिः दक्षजन्मः प्रचेदेभ्यः तत्पुत्रीणां च सन्ततिः यतः देवासुरनराः तिर्यङ्नग कगादयः त्वाष्ट्रस्य जन्म निधनं पुत्रयोः च दितेः द्विजाः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तर अनुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तर अवताराश्च विष्णोः हयशिरादयः कौर्मदान्वन्तरं मात्स्यं वामनं च जगत्पतेः क्षीरोदमतनं तद्वत् अमृतार्थे दिवौकसां देवासुरमहायुद्धं राजवंश अनुकीर्तनं विश्वाकुजन्म तद्वंशः सुद्युम्नस्य महात्मनः इला उपाख्यानम् अत्र उक्तं तारा उपाख्यानमेव च सूर्यवंश अनुकथनं शशाद आद्या नृगादयः सौकन्यंश्च अथ शर्यातेः ककुस्तस्य च धीमतः खट्वाङ्गस्य च मान्धातुः सौबरेः सगरस्य च रामस्य कौसलेन्द्रस्य चरितं किल्बिष अपहं निमेः अङ्गपरित्यागः जनकानां च सम्भवः रामस्य भार्गवेन्द्रस्य निक्षत्रकरणम्भुवः ऐलस्य सोमवंशस्य ययातेः नहुषस्य च दौष्यन्तेः भरतस्यापि शन्तनोः तत्सुतस्य च ययातेः ज्येष्ठपुत्रस्य यदोः वंश अनुकीर्तितः यत्र अवतीर्णः भगवान् कृष्णाख्यः जगदीश्वरः वसुदेवगृहे जन्म ततो वृद्धिश्च गोकुले तस्य कर्माणि अपराणि कीर्तितानि असुरद्विषः पूतना असुपयपानं शकट उच्चाटनं शिशोः तूर्णावर्तस्य निष्पेषः तथैव भगवत्सयोः धेनुकस्य सह भ्रातुः प्रलम्बस्य च संशयः गोपानां च परित्राणं दावाग्रे परिसर्पतः धमनं कालियस्य आहेः महाहेः नन्दमोक्षणं व्रतचर्या तु कन्यानां यत्र तुष्टः अच्युतः व्रतैः प्रसादः यज्ञपत्नीभ्यः विप्राणां च अनुतापनं गोवर्धन उद्धारणं च शक्रस्य सुरभेः अथ यज्ञाभिषेकं कृष्णस्य स्त्रीभिः क्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धेः वधः अरिष्टस्य केशिनः अक्रूर आगमनं पश्चात् प्रस्थानं रामकृष्णयोः व्रजस्तीनां विलापश्च मथुरा आलोकनं ततः गजमुष्टिकचाणूर कंसादीनां च योवधः मृतस्य आनयनं सूनोः पुनः सान्दीपने गुरोः मथुरायां निवसता यदुचक्रस्य यत्प्रियं कृतम् उद्धवरामाभ्यां युतेन हरिणा द्विजाः जरासन्धसमानीत सैन्यस्य बहुशः वधः घातनं यवनेन्द्रस्य कुशस्थल्यानिवेशनम् आदानं पारिजातस्य सुधर्मायाः सुरालयात् रुक्मिण्याः हरणं युद्धे प्रमथ्य द्विषतोः हरे न तद्वचस्त्रिपदं हरेः यशः जगत्पवित्रं प्रगृणीत कर्हिचित् तद्वांशतीर्थं न तु हंससेवितं यत्र अच्युतः तत्र हि साधवः अमलाः स वाग्विसर्गः जनता अगसम्प्लवः यस्मिन् प्रतिश्लोकम् अबद्धवती अपि नामानि अनन्तस्य यशो अंकितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमपि अच्युतमाववर्जितं न शोभते ज्ञानम् अलं निरञ्जनं कुतः पुनः शश्वद् अभद्रम् ईश्वरे न हि अर्पितं कर्म यद् अपि अनुत्तमं यशश्रियामेव परिश्रमः परः वर्णाश्रम आचार तपश्रुतादिषु विस्मृतिः श्रीधरपादपद्मयोः
गुण अनुवाद श्रवणादिभिः हरेः विस्मृतिः कृष्णपदारविन्दयोः चिनोति अभद्राणि शमं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं यूयं द्विजाग्रयाः बथ भूरिभागाः यशश्वद आत्मनि अखिलात्मभूतं नारायणं देवम् अदेवमीशम् अजस्रभावाः भवता भजत आविवेश्य अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षि वक्त्रात् प्रायोपवेशे नृपतेः परीचितः सदसि ऋषीणां महतां च शृण्वताम् एतद्वः कथितं विप्राः कथनीय उरुकर्मणः माहात्म्यं वासुदेवस्य सर्व अशुभविनाशनं य एवं श्रावयेत् नित्यं यामक्षणम् अनन्यदीः श्रद्धावान् यः अनुशृण्यात् पुनाति आत्मानमेव सः द्वादश्याम् एकादश्यां वा शृण्वन् आयुष्यवान् भवेत् पठति अनशनन् प्रयतः ततो भवति अपातकी पुष्करे मथुरायां च द्वारवत्यां यत आत्मवान् उपोष्य संहितां एतां पठित्वा मुच्यते भयात् देवताः मुनयः सिद्धाः पितरः मनवः नृपाः यच्छन्ति कामान् प्रणतः शृण्वतः यस्य कीर्तनात् रुचः यजूंषि सामानि द्विजः अधीत्य अनुविन्दते मधुकुल्या घृतकुल्याः पयकुल्याश्च तत्फलं पुराणसंहितां एताम् अधीत्य प्रयतः द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत् विप्रः अधीत्य आप्नुयात् प्राज्ञां राजन्य उदधिमेखलां वैश्यः निधिपतित्वं च शूद्रः शुद्ध्येत पातकात् कलिमलसंहतिकालनः अखिलेशः हरिः इतरत्र न गीयते हि अभीक्ष्णम् इहतो पुनर्भगवान् अशेषमूर्तिः परिपठितः अनुपदं कथाप्रसङ्गैः तम् अहम् अजम् अनन्तम् आत्मतत्त्वं जगत् उदयस्थितिसंयम आत्मशक्तिं द्विपतिभिः अजशक्रशङ्कराद्यैः दुरवसितस्तवम् अच्युतं नतोऽस्मि उपचित नवशक्तिभिः स्व आत्मनि उपरचित स्थिरजङ्गम आलयाय भगवते उपलब्धिमात्र दाम्ने सुरषभाय नमः सनातनाय स्वसुखनिवृत्तचेताः तद्यदुस्थ अन्यभावः अपि अजितरुचिरलीला आकृष्टसारः तदीयं व्यतनुतकृपया यः तत्त्वदीपं पुराणं तम् अखिलवृजिनघ्नं व्याससूनुं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंससंहितायां द्वादशस्कन्धार्थनिरूपणं नाम द्वादशोऽध्यायः। श्रीहरये नमः। अथ त्रयोदशोऽध्यायः। सूत उवाच यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यै च वैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थित तद्गतेन मनसा पश्यन्ति यं योगिनः यस्यान्तं न विदुःसुरासुरगणा देवाय तस्मै नमः। पृष्ठेभ्यां यत् अमन्दगमन्दरगिरिग्रावाग्रकण्डूयनात् निद्रालोहो कमटाकृतेः भगवतः व्याश्वासानिलाः पान्तुवः यत्संसारकलानुवर्तनवशात् वेळानिवेन अम्बसां यातायातमतन्द्रितं जलनिदेहेन अद्यापि विश्राम्यति। पुराणसंख्या सम्भूतिम् अस्य वाच्यप्रयोजने दानं दानस्य माहात्म्यं पाडादेश्च निबोधत। ब्राह्मं 10,000 पाद्मं 55 च श्रीवैष्णवं 23 24 शैवकं 18 श्रीभागवतं नारदं 25 मार्कण्डं 9 अह्नं च 10 5 14 भविष्यं स्यात् तथा 500 च 10 8 ब्रह्मवैवर्तं लिङ्गं 11 एव तु 24
चतुर्विंशतिवाराहम् 81सहस्रकं स्कान्दं 100 तथा च एकं वामनं 10 कीर्तितं कौर्वं 17 मास्यं तत्तु 14 एकोनविंशतिसौपर्णं ब्रह्माण्डं 12 एव तु एवं पुराणसन्दोहः चतुर्लक्ष उदाहृतः तत्र 18 श्रीभागवतम् इष्यते इदं भगवता पूर्वं ब्रह्मणे नाभिपङ्कजे स्थिताय भवभीताय कारुण्यात् सम्प्रकाशितम् आदिमध्यावसानेषु वैराग्य आख्यानसंयुतं हरिलीलाकथाव्रात अमृत आनन्दित सत्सुरं सर्ववेदान्तसारं यत् ब्रह्मात्म एकत्वलक्षणं वस्तु अद्वितीयं तत् निष्ठं कैवल्य एकप्रयोजनं प्रौष्ठपद्यां पौर्णमास्यां हेमसिंहासनसमन्वितं ददाति यः भागवतं स याति परमां गतिं राजन्ते तावदन्यानि पुराणानि सतां गणे यावत् न दृश्यते साक्षात् श्रीमद्भागवतं परं सर्ववेदान्तसारं हि श्रीभागवतमिष्यते तद् रसामृततृप्तस्य न अन्यत्र स्याद् रतिः क्वचित् निम्नगानां यथा गङ्गा देवानाम् अच्युतः यथा वैष्णवानां यथा शम्भुः पुराणानाम् इदं तथा श्रोत्राणां चैव सर्वेषां यथा काशीः अनुत्तमा तथा पुराणव्रातानां श्रीमद्भागवतं द्विजाः श्रीमद्भागवतं पुराणममलं यद्वैष्णवानां प्रियं यस्मिन् पारहंस्यम् एकम् अमलं ज्ञानं परं गीयते तत्र ज्ञानविरागभक्तिसहितं नैष्कर्म्यम् आविष्कृतं तच्छृण्वन् विपठन् विचारणपरः भक्त्या विमुच्येत् नरः कस्मै येन विभासितः अयम् अतुलः ज्ञानप्रदीपः पुरा तद्रूपेण च नारदाय मुनये कृष्णाय तद्रूपिणा योगीन्द्राय तदात्मना अथ भगवत् राधाय कारुण्यतः तच्छुद्धं विमलं विशोकम् अमृतं सत्यं परं धीमहि नमस्तस्मै भगवते वासुदेवाय साक्षिणे य इदं कृपया कस्मै व्याचचक्षे मुमुक्षवे योगीन्द्राय नमस्तस्मै शुकाय ब्रह्मरूपिणे संसारसर्पदष्टं यः विष्णुरातम् अमुमुचत् भवे भवे यथा भक्तिः पादयोः तव जायते तथा कुरुष्व देवेश न अतः त्वं नः यतः प्रभो नाम संकीर्तनं यस्य सर्वपापप्रणाशनं प्रणामः दुःखशमनः तं नमामि हरिं परम् इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसाहस्र्यां पारमहंस्यां संहितायां द्वादशस्कन्धे त्रयोदशोऽध्यायः इति 12 स्कन्धः समाप्तः सम्पूर्णो अयं ग्रन्थः ॐ तत्सत् श्रीहरये नमः।